हरो हरिः पवित्रीकरणविनियोगः तद्विष्णुं परं पद सदा पश्यन्ति सुरयः। त्रिदिवं चक्षुरातनु नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ पञ्चामृतस्रोतेन जलशुद्धीकरणविनियोग पञ्चामृतेन अपुताल सर्वदेवताभ्यो पञ्चामृतेन प्रतिष्ठां कुर्यात्। ॐ दिनदाता बृहस्पतीन्द्रस्य तेन तेजपापि ब्रह्मणादिवातवे जीवनवश्रिजासनमन्त्रस्य वैर्पुष्टरुषिर्त्वरिछन्दः श्रीकुर्मदेवतानन्तबीजं पृथिवीशक्त्यन्तरिक्षग्रहकं। ॐ आसनं ग्रहण विनियोगं पृथिवी त्वया श्रुता लोकादेवी त्वं विष्णुना त्वं च धारयमानिते पवित्रे आसनं कुरु। गुरुदेवाय नमः। परमगुरुभ्यो नमः। प्रथम मेखलाय यज्ञमेखलाय नमः। ब्रह्मणे नमः। विष्णवे नमः। महेश्वराय नमः। ॐ रुद्राणि भवती मा पार्वतीभ्यो नमः। यज्ञमेखलाय नमः। ॐ अयम् आरम्भकर्माय शुभाय भवतु पवित्रकर्मिन्द्रोगः तत।